नित्यपुष्पा नित्यफलाः तरवस्कन्धविसृताः काले वर्षी च पर्जन्यः सुखस्पर्शः च मारुतः ब्राह्मणा क्षत्रिया वैश्याः शूद्रा लोभविवर्जिताः स्वकर्मसु प्रवर्तन्ते तुष्टाः स्वैरेव कर्मभिः आपन् प्रजाधर्मरता रामेशासदिनावृताः सर्वे लक्षणसम्पन्नाः सर्वे धर्मपरायणाः दशवर्षशतानि च भ्रातृभिः सहितः श्रीमान् रामो राज्यमकारयत् धर्म्यं यशस्यमायुष्यं राज्ञां च विजयावहम् आदिकाव्यमिदं त्वार्षं पुरा वाल्मीकिना कृतं यः पठेत् शृणुयाल्लोके वरः पापाद्विमुच्यते पुत्रकामस्तु पुत्रान् वै धनकामो धनानि च लभते मनुजो लोके श्रुत्वा रामाभिषेचनं महीं विजेते राजा रिपुंश्चाप्यधितिष्ठति राघवेण यथा माता सुमित्रालक्षणेन च भरतेनेन कैकेयी जीवपुत्रास्तदा स्त्रियः श्रुत्वा रामायणमिदं दीर्घमायुश्च विन्दति रामस्य विजयं चैव सर्वमक्लिष्टकर्मणः शृणोति य इदं काव्यम् आर्षं वाल्मीकिना कृतं सद्दधानो जितक्रोधो दुर्गाण्यति तरत्यसौ समागम्य प्रवासान्ते लभते चापि बान्धवैः प्रार्थितां च वरान् सर्वान् प्राप्नुयादिह राघवात् श्रवणेन सुराः सर्वे प्रीयन्ते सम्प्रशृण्वतां विनायकाश्च शाम्यन्ति गृहे तिष्ठन्ति यस्य वै विजयेत महीं राजा प्रवासी स्वस्तिमान् व्रजेत् स्त्रियो रजस्वलाः श्रुत्वा पुत्रान् सूयुरनुत्तमान् पूजयन्स पटं क्षेमम् इतिहासं पुरातनं सर्वपापात् प्रमुच्येत दीर्घमायुरवाप्नुयात् प्रणम्य सरसा नित्यं श्रोत्रव्यं क्षैत्रियैर्द्विजात् ऐश्वर्यं पुत्रलाभश्च भविष्यत् न संशयः रामायणमिदं कृत्स्नं शृण्वतः पठतस्तदा प्रीयते सततं रामः सह विष्णुसनातनः आदिदेवो महाबाहुः हरिनारायणः प्रभुः साक्षात् रामो रघुश्रेष्ठः शेषो लक्ष्मण उच्यते कुटुम्बवृद्धिं धनधान्यवृद्धिं स्त्रियश्च मुख्या सुखमुत्तमञ्च श्रुत्वा शुभं काव्यमिदं महार्दं प्राप्नोति सर्वां भुविचार्दसिद्धिम् आयुष्यमारोग्ययशस्वम् सौभ्रातृबुद्धिकरं सुखञ्च श्रोतव्यमेतन्नियमेन सद्भिः आख्यानयोजस्करमृद्धिकामैः एवमेतत् पुरावृतम् आख्यानं भद्रमस्तु वः प्रव्याहरत विश्रब्दं बलं विष्णोः प्रवर्धतां देवाश्च सर्वे तुष्यन्ति श्रवणात् ग्रहणात् तथा रामायणस्य श्रवणात् तुष्यन्ति पितरस्तथा भक्त्या रामस्य ये चेमां संहितां ऋषिणा कृतां लेखयन्तीह च नराः तेषां वासः त्रिविष्टपे इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे श्रीरामपट्टाभिषेको नाम अन्तिमसर्गः समाप्तः।